सोयं विश्वे सोयं विश्वे विसर्ग दत्त हृदयः विसर्ग दत्त हृदयः संपश्यमानस्वयं बोधं खल्वन वाप्य विश्वविषयं चिंताकुलस्तस्तिवान् तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीम् वाणी मे नमसि श्रवः श्रुतिसुखां कुर्वंस्तपः प्रेरणां। Now let us repeat the sloka again. सोयं विश्वे विसर्ग दत्त हृदयः संपश्यमानस्वयं बोधं खल्वन वाप्य विश्वविषयं चिंताकुलस्तस्तिवान् तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीम् वाणी मे नमसि श्रवः श्रुतिसुखां कुर्वंस्तपः प्रेरणां। Now let us try the sloka line by line slowly. सोयं विश्वे विसर्ग दत्त हृदयः संपश्यमानस्वयं बोधं खल्वन वाप्य विश्वविषयं
चिन्दाकुलस्तस्तिवान् बोधं खल्वन वाप्य विश्वविषयम् चिन्ताकुलस्तस्थिवान् तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसी तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसी वाणी मे नमसि श्रवः श्रुतिसुखां कुर्वंस्तवः प्रेरणाम् वाणी मे नमसि श्रवः श्रुतिसुखां कुर्वंस्तवः प्रेरणाम् Now again let us repeat the sloka line by line slowly, okay? Soyam Vishva Visarga Datta Hridayah Sampashyamana Svayam Soyam Vishva विसर्गदत्तहृदयः सम्पश्यमानस्वयं बोधं खल्वन वाप्य विश्वविषयं चिन्दाकुलस्तस्तिवान् बोधं खल्वन वाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसी तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसी वाणी मे नमसि श्रवः श्रुतिसुखां कुर्वंस्तवः प्रेरणाम् वाणी मे नमसि श्रवः श्रुतिसुखां कुर्वंस्तवः प्रेरणाम् Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? Soyam Vishva Visarga Datta Hritayah Sampashyamana Svayam Bodham Khalvana Vapya Vishva Vishayam Chintakulastasthivan तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसी वाणी मे नमसि श्रवः श्रुतिसुखां कुर्वंस्तवः प्रेरणाम् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द गुरुवायूरप्पा चरणम्